ओम नमो भगवते रुद्राय उत्तरमुखाय नमः ईशानः सर्वविद्यानां ईश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदा शिवो व्यक्तगुणेतरं परतरं शत्रुं च षट्वात्मकं तस्मादुत्तमक्षरमिति ध्येयं सदा योगिभिः समस्तमन्त्रजनकं सूक्ष्मादिसूक्ष्मात्तरं शान्तं पञ्चममेश्वरस्य वदनं खं व्याप्ति तेजोमयम् ॐ नमो भगवते रुद्राय मुखाय नमः पूर्वे पशुपतिः पातु दक्षिणे पातु शङ्करः पातु विश्वेशो नीलकण्ठस्तथोत्तरे ईशान्यां पातु मां शर्वो आग्नेयां पार्वतीपतिः पातु मे रुद्रो वायव्यान्नीलोहितः ऊर्ध्वे त्रिलोचनः पातु अधरायां महेश्वरः दशदिभ्यस्तु सर्वतः पातु शङ्करः रुद्रो रुद्रमर्चयेत् पूर्वकञ्जमहोमार्चनाभिषेकविधिव्याख्यास्यामः नाटे रुद्रशिवादनो रघोरा पापनाशिनी शिखायै नमः तेषागो सहस्रयोजने वधन्वानि तन्मसि सहस्राणि सहस्रशो ये रुद्राधिभूम्या सहस्रयोजने वधन्वानि तन्मसि लाटाय नमः शिवानो अश्वेश्वरीरिषः वीरान्मानो रुद्रभाविलो रथीर्हविष्मन्तो नमसामि धेमते नमः अदत्यसकस्तकौ सहस्राक्षिषते शुधे मुखा शिवो न सुमना मुखाय नमः शेषागौ सहस्रयोजने वधन्वानि तन्मधी नीलग्रीवाश्रितिकण्ठादिवगो रुद्रा उपश्रिता सहस्रयोजने वधन्वानि तन्मसि उपकण्ठाय नमः बाहुभ्यामुतते नमो बाहुभ्यां तपधन्वने बाहुभ्यां नमः दुर्वीढस्तमहस्ते बभूवते धनुः अस्मान् विश्वतस्त्वमयक्ष्मया परित्वजा बाहुभ्यां नमः तीर्थानि प्रचरन्ति सुखावन्तो निषङ्गिनः शेषागौ सहस्रयोजने वधन्वानि तन्मसि